वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य तावत् परमलघुमञ्जूषाम् अधिकृत्य तत्र परमलघुमञ्जूषायां दशमः पाठः भवति शाब्दबोध सहकारी कारणानि इत्यस्य द्वितीयः भागः। इतः पूर्वस्मिन् पाठेपि शाब्दबोध सहकारी कारणानि इत्येव पाठस्य नाम आसीत्। तत्र कश्चन अंशः उक्तः आकांक्षा विषये। अधुना योग्यता आसक्तिः तात्पर्यम् इत्येतत् स्वीकृत्य द्वितीयः पाठः भवतां कृते पाठ्यते। तत्र मुख्यांशाः भवन्ति योग्यतायाः स्वरूपं, तत्र नैयायिकमतं तस्य खण्डनं, ततः आसक्तिः तात्पर्यम् इत्यनया रीत्या एते मुख्यांशाः भवन्ति अस्मिन् पाठे, ये प्रतिपादनीयाः वर्तन्ते। एवञ्च अस्माकम् अद्यतनपाठोऽपि शाब्दबोधसहकारी कारणान्याश्रित्यैव प्रवर्तिष्यते। पूर्वस्मिन् पाठे शाब्दबोध सहकारी कारणेषु अन्यतमस्य आकांक्षाख्य सहकारी कारणस्य विषये विस्तरेण पठितमासीत्। अस्मिन् पाठे योग्यता आसक्ति तात्पर्याणि अधिकृत्य अध्यापयामि। तत्र इतः प्राक् यदधीतं तस्य किञ्चित् स्मरणं भवतु इति कृत्वा पुनः उच्यते शाब्दबोध रूप कार्यं प्रति वृत्तिज्ञानं कारणं भवति। तथैव सत्यपि वृत्तिज्ञाने तत्सहकारी कारणानाम् अभावे शाब्दबोधः न स्यात्। अतः शाब्दबोध सहकारी कारणानाम् अपेक्षा वर्तते। तत्रापि न केवलस्य आकांक्षा रूप सहकारी कारणमात्रेण शाब्दबोधोदयः, अपितु योग्यता आसक्ति तात्पर्याणामपि सहकारित्वं शाब्दबोधजनने अस्ति इति सर्वैरपि शास्त्रकारैः स्वस्वमतरीत्या तेषाम् आवश्यकत्वम् अङ्गीक्रियते। तत्र यथा प्रतिपादितं घटमानय इत्यादौ आकांक्षया परस्परम् अन्वयादिकम् उपपद्यते, तेन अर्थबोधो जायते। परन्तु सिञ्चति इति सेकक्रिया प्रयोगे सेकक्रियायां करणीभूतस्य द्रवद्रव्यस्य आकांक्षा जायते केन इति। परन्तु तत्र सत्यां हि आकांक्षायां यदि केनचित् वह्निना इति प्रयुज्यते चेत् तत्र पदार्थानाम् अन्वयस्तु भवति, तथापि शाब्दबोधः नैव उत्पद्यते। अत एव वह्निना सिञ्चति इति वाक्यम् अयोग्यम्। कारणं च स्पष्टं, यत् जलस्य यथा सेकक्रियाकरणत्वं सम्भवति न तथा वह्नेः, तत्र तादृश योग्यतायाः अभावात्। एवं आसक्तिर्नाम प्रकृतान्वय बोधाननुकूल पदाव्यवधानं, तेन गिरिः भुक्तम् अग्निमान् देवदत्तेन इत्यादिषु अपि न शाब्दबोधः। यतस्तत्र गिरिशब्दस्य अग्निमान् इति शब्देन अन्वयः वक्तव्यः, तथापि मध्ये भुक्तमिति अनन्वय योग्यस्य पदस्य उच्चारणेन व्यवधान कारणात् शाब्दबोधाभावः। एवमेव प्रकरणादिना कस्यचित् शब्दस्य एकस्मिन् अर्थे निर्धारणम् एतत् पदं वाक्यं वा एतदर्थबोधाय उच्चारणीयम् इति इच्छारूपम् इति तात्पर्य स्वरूपम् इत्यर्थः। यथा सैन्धवमानय इति प्रयुक्ते भोजन प्रकरणे लवणं, यात्रा प्रकरणे च अश्वस्य आनयनं युक्तम् इति गम्यते। एतत् सर्वमपि भवन्तः अस्मिन् पाठे विस्तरेण ज्ञास्यन्ति। एवञ्च अत्र योग्यता आसक्ति तात्पर्याणि इति इमानि मुख्यानि पाठ्यांशतत्वानि भवन्ति। तत्र योग्यतायाः स्वरूपं किं नाम का नाम योग्यता इति प्रतिपादनीयम्। अधुना तत्र शाब्दबोधस्य द्वितीयं सहकारी कारणं भवति योग्यता इति। परस्पर अन्वय प्रयोजक धर्मवत्वम् इति तस्याः लक्षणं।
योग्यतायाः। परस्परं यः अन्वयः तस्य प्रयोजकः यः धर्मः तद्वत्वं योग्यता एवञ्च परस्पर अन्वय बाधाभावः योग्यता इति वक्तुं शक्यम्। तेन एतादृशार्थ स्वीकारादेव पयसा सिञ्चति इति वाक्यं योग्यं भवति। तत्र अस्ति सेकान्वय प्रयोजक द्रवद्रव्यत्वं योग्यता जले। कारणत्वेन जलान्वय प्रयोजक आर्द्रीकरणत्वं योग्यता सेक क्रियायाम्। अस्य अयं भावः पूर्वोक्तस्य सेक क्रिया तेनैव वस्तुना संभवति यद् द्रवद्रव्यं स्यात् सेकस्य धारारूपत्वात् जले च तद्विद्यते इति जले सेकान्वय प्रयोजक द्रवद्रव्यत्वं योग्यता। सिञ्चति इति क्रिया अस्यां करणत्वेन जलान्वय प्रयोजक आर्द्रीकरणत्वं योग्यता अस्ति। तस्मात् पूर्वोक्तायाः योग्यतायाः सत्वात् पयसा सिञ्चति इति वाक्यं योग्यम्। पूर्वोक्त रूपायाः योग्यतायाः अभावाच्च वह्निना सिञ्चति इति वाक्यं न योग्यं यतः वह्निः सेकान्वय प्रयोजक द्रवद्रव्यं नास्ति। अत्र नैयायिकाः किं कथयन्ति इत्यपि ज्ञातव्यम्। वह्निना सिञ्चति इति एतादृश स्थले योग्यतायाः अभावात् नान्वयबोधः इति तेपि स्वीकुर्वन्ति, किन्तु प्रत्येकं पदार्थबोधमात्रम् इति तेषां मतम्। एतादृश स्थले शाब्दबोधः न भवति, केवलं पृथक् पृथक् पदजन्य प्रतीतिरेव भवति इति ते कथयन्ति। शाब्दबोधाभावस्तु बाधादिकारणसत्वात् एक पदार्थे अपर पदार्थ संबंध रूपायाः योग्यतायाः अभावात् न भवति इति तैः प्रतिपादितं मुक्तावली इत्यादिषु। अधुना एतहि यदुक्तम् एक पदार्थे अपर पदार्थ संबंध रूपायाः योग्यतायाः अभावात् नाम तत्र शाब्दबोधाभावः बाधादि कारणात् भवति इति बाधसत्वात् तदधुना निराक्रियते। तदित्थम् तैः यदुच्यते वह्निना सिञ्चति इति एतादृश स्थले बाधादि कारणसत्वात् शाब्दबोधो न भवति इति तत् अयुक्तं, यतः सर्वत्रापि बोधार्थस्य बोधविषयत्वेन सत्वात् बाधाभावः। यतः बुद्धिस्थः पदार्थः सर्वत्रापि बोधस्य विषयो भवति, तेन बाधस्य कुत्रापि अभावात् न तथा वक्तुम् उचितम्। अत्रार्थे हरिकारिकापि प्रमाणमस्ति। तथा हि अत्यन्तासत्यपि ह्यर्थे ज्ञानं शब्दः करोति च इत्युक्तम्। अत्यन्तासत्यपि ह्यर्थे ज्ञानं शब्दः करोति च। कः अर्थः अस्याः कारिकायाः इति चेत् यस्य पदार्थस्य बाह्ये जगति सर्वथा अभावः अत्यन्तासत् सर्वथा अभावः विद्यते, तद्विषयेऽपि प्रयुक्तः शब्दः तद्विषयकं ज्ञानं जनयत्येव। एवञ्च शाब्दबोधं प्रति न बाधज्ञानं प्रतिबन्धकम् इति सिद्धम्। अतः बाधज्ञानस्य बोधं प्रतिबन्धकत्वाभावादेव बन्ध्यासुतादि शब्दानां प्रातिपदिकत्वम् इति अस्माभिः शक्तिप्रकरणे बोधार्थनिरूपणे तत्र विस्तरेण व्याख्यातं। तत्र एकः श्लोकः उद्धृतः आसीत्, पुनः स्मार्यते। एष बन्ध्यासुतो याति खपुष्पकृतशेखरः कूर्मक्षीरच्चये स्नातः शशशृङ्गधनुर्धरः इति। अत्र प्रकृतश्लोके बन्ध्यासुतः खपुष्पं कूर्मक्षीरं शशशृङ्गः इत्यादि ये पदार्थाः वर्णिताः, तेषाम् अस्माकं शाब्दिकानां मते बाह्यत्वेन शून्यत्वेन नाम अप्रसिद्धत्वेपि बुद्धि परिकल्पित वाच्यार्थत्वमादाय अर्थवत्वादेव प्रातिपदिकत्वात् सुबादि विभक्त्युत्पत्तिः भवति। यदि बौद्ध पदार्थः नाङ्गीक्रियेत तर्हि बन्ध्यायाः सुतोत्पत्तेः सुतराम संभवात् यानक्रियायाम् असंभवः। एवमेव आकाशे पुष्पाणाम् अभावात् कूर्मपत्नीनां नाम कच्छपीनां क्षीरस्य असंभवेन तत्समुदाये स्नानासंभवात्। शशस्य शृङ्गाणामेव अभावात् तन्निर्मित धनुषः अपि असंभवाच्च एतादृशानां केषाञ्चिदपि अर्थानाम् असंभवेन
प्रातिपदिकत्वं न स्यादेव। तदभावे च विभक्त्युत्पत्तिरपि न भवति इत्यपि ज्ञातव्यम्। एवञ्च अनेन स्पष्टं यत् बाधज्ञानं न बोधं प्रति प्रतिबन्धकम्। किञ्च वह्निना सिञ्चति इत्यादौ यदि बोध एव न स्यात् तर्हि तद्वाक्य प्रयोक्तारं पुरुषं प्रति अद्रवेण कथं सेकं ब्रवीषि इति उपहासश्च अस्माभिः कथं क्रियते? स च उपहासः यदि अस्माकं बोधः न जातश्चेत् कथं वा युज्येत इति अनुभवसिद्धोऽयं विषयः। तेन वह्निना सिञ्चति इत्यत्र प्रत्येकं बोधः भवति इति नैयायिकोक्तं न सम्यक्। अत्र कश्चन प्रश्नः मध्ये भवति, यद्येवं बाधस्थलेपि भवतां शाब्दबोधो भवति तर्हि शशशृङ्गादीनाम् आनयने प्रवृत्तिरपि स्यात् इति नैयायिकानाम् अस्माकं प्रति आक्षेपः। नाम बाधस्थलेपि शाब्दबोधः भवति तर्हि शशशृङ्गादीनाम् आनयनादिषु प्रवृत्तिः कुतो न दृश्यते तथा इति तेषाम् आक्षेपः। तस्य आक्षेपस्य समाधानम् एवं भवति, वाक्यार्थबोधे जाते बुद्धार्थ विषये प्रवृत्तिस्तु नैव भवति, बुद्धार्थे अप्रामाण्य ग्रहात्। अस्य अयं भावः, बाधस्थलेपि बोधस्तु जायते किन्तु ज्ञातेऽर्थे प्रामाण्यग्रहः न भवति, प्रत्युत अप्रामाण्यग्रहः तत्र जायते। अप्रामाण्यज्ञानं च न प्रवृत्ति प्रयोजकम्। तेन प्रवृत्ति प्रयोजक ज्ञानाभावे प्रवृत्तिरपि न इति लघुमञ्जुषायाम् इतोपि विस्तरेण प्रतिपादितमस्ति नागेशभट्टेन। तत्र हि अर्थनिष्ठ योग्यतापि शाब्दबोधे कारणम् इति लिखितं। वस्तुतः बाधज्ञानं न क्वापि ज्ञाने प्रतिबन्धकं, तत्कालेपि हि सत्यां सामग्र्यां जायते एव ज्ञानम्। तत्र स्वसामग्रीवशात् द्वयोरपि ज्ञानयोः जातयोः यत्र ज्ञाने सदोषसामग्रीजन्यत्वग्रहः तत्र अप्रामाण्यग्रह इत्येव मर्यादा जायसी। यथा द्वाभ्यां प्रयुक्ते गेहे घटो अस्ति, गेहे घटो नास्ति इति परस्पर विरुद्धे इत्यादि कथनेन बाधज्ञानस्य अप्रामाण्यजनकत्वम् उपपाद्य परेतु इति कृत्वा परेतु इत्यारभ्य नागेशभट्टानां स्वीयं मतम्। अन्वय प्रयोजक समभिव्याहृत कार्यशक्तिमत्वं योग्यता सा च शाब्दबोधे भासते। अतएव घटेन जलमाहर इत्यादौ सच्छिद्रेतरस्य जलाहरण शक्तिमत्वेन सच्छिद्रेतरत्व प्रकारकः बोधः इति। कः अभिप्रायः इत्युक्ते, यदा घटेन जलमाहर इति उच्यते तदानीं सच्छिद्रघटे जलमानेतुं न शक्यते। सच्छिद्रघटे जलानयनस्य असंभवात् तत्र सच्छिद्रेतरत्व प्रकारकः एव बोधः तत्र जायते इत्यनेन नैयायिकोक्तं बाधकारणात् योग्यताभावः इत्यादि यत् उक्तं तद् अस्माभिः अनेन कथनेन प्रत्युक्तम्। इत्थं योग्यतायाः विषयः समाप्तः। अतः परम् अपरं सहकारी कारणं भवति आसक्तिः, तद्विषये चर्चां कुर्मः। तत्र का नाम आसक्तिः इति चेत्, प्रकृतान्वय बोध अननुकूल पदाव्यवधानम् आसक्तिः। अस्य लक्षणस्य अयमर्थः, प्रकृतः नाम प्रस्तुतः यः अन्वयबोधः तस्य अननुकूलानाम् अजनकानां पदानाम् अव्यवधानम्। अननुकूलानां नाम अजनकानां पदानाम् अव्यवधानं ययोः पदयोः परस्परम् अन्वयबोधजनकत्वे तात्पर्यं तयोः पदयोः प्रकृतान्वयबोधस्य अननुकूलपदेन अजनकपदेन अव्यवधानम् आसक्तिः इति। यथा गिरिरग्निमान् इति आसन्नम्, अनासन्नञ्च गिरिर्भुक्तमग्निमान् देवदत्तेन। अत्र हि गिरिरग्निमान् इति भुक्तं देवदत्तेन इति वाक्यम्। एकं वाक्यं गिरिरग्निमान्, द्वितीयं वाक्यं भुक्तं देवदत्तेन इति।
गिरिः अग्निमान् इत्येतत् पदद्वयं हि परस्परम् अन्वययोग्यम् एवमेव भुक्तं देवदत्तेन इति पदद्वयम् यदा परस्परम् अन्वेतुं योग्ययोः द्वयोः पदयोः मध्ये अनन्वययोग्येन केनचित् पदेन व्यवधानं जायते तदा आसक्तेः अभावात् बोधो नैव भवति इति तात्पर्यम्। इदमत्र ज्ञेयम्। आसक्तिर्हि मंदबुद्धेः अविलंबेन शाब्दबोधे कारणम् यतः अमन्दबुद्धेस्तु आसक्त्यभावेपि पदार्थोपस्थितौ आकांक्षया उदितः अविलंबेनैव बोधः भवति तेन न आसक्तेः शाब्दबोधे कारणत्वम् यतः व्युत्पन्नस्तावद् अमन्दबुद्धिः पूर्वोक्तादि स्थलेषु भुक्तमिति उच्चारिते केन भुक्तमिति कर्त्राकांक्षयैव भुक्तमिति क्रियापदेन अन्वेतुं योग्यं देवदत्तेन इति कर्तृपदं संबध्नाति ततः तस्य शाब्दबोधः उदेति। आसक्तिर्हि मंदबुद्धेरेव शाब्दबोधे प्रयोजिका न तु अमन्दबुद्धेः इत्यत्र प्रमाणं कथयति ग्रन्थकारः नपदान्त इति सूत्रे भाष्ये ध्वनितमेतत्। कथं ध्वनितं तत्र भाष्ये इत्युक्ते प्रतिषेधे स्वर दीर्घयलोपेषु लोपाजादेशो न स्थानिवदिति वक्तव्यम्। चिकीर्षकः प्रतिदीव्नः ब्राह्मणकण्डूतिः येषु स्थानिवद्भावात् स्वरादयो भवन्ति। पंचारत्नयः कीर्योः वाय्वोः येषु स्थानिवद्भावात् स्वरदीर्घयलोपादयो न भवन्ति इत्युक्त्वा तत्तर्हि वक्तव्यं न वक्तव्यम् इह हि लोपोऽपि प्रकृतः आदेशोऽपि विधिग्रहणमपि प्रकृतमनुवर्तते दीर्घादयोऽपि निर्दिश्यन्ते केवलं तत्रापि सम्बन्धमात्रं कर्तव्यम्। स्वरदीर्घयलोपविधिषु लोपाजादेशो न स्थानिवदिति। आनुपूर्वेण सन्निविष्टानां यथेष्टम् अभिसंबन्धः शक्यते कर्तुम् इति। एवञ्च आनुपूर्वेण सन्निविष्टानां यथेष्टम् अभिसंबन्धः शक्यते कर्तुं न च एतानि आनुपूर्वेण सन्निविष्टानि अनानुपूर्वेणापि सन्निविष्टानां यथेष्टम् अभिसंबन्धो भवति। तद्यथा अनड्वाहमुदहारि या त्वं हरसि शिरसा कुंभं भगिनी साचीनमभिधावन्तमद्राक्षीः इति। तस्य यथेष्टमपि संबंधः उदहारी भगिनी या त्वं कुंभं हरसि शिरसा अनड्वाहं साचीनम् अभिधावन्तमद्राक्षीरिति। तत्र भाष्ये यदुक्तं तस्य सर्वस्यापि अधुना कः आशयः इति उच्यते। स्वरदीर्घयलोपानाम् आनुपूर्वेण नाम पदान्तरेण अव्यवधान रूप आसत्य सूत्रे पाठाभावेपि अनुवृत्तानां लोपादीनां द्विर्वचने लोपादेशस्य असंभवात् सवर्णादि विधौ तु तस्यैव संभवात् न तेषां लोपः विशेषणम्। पदान्ते तु यद्यपि संभव व्यभिचारौ स्तः तथापि पदान्त इति योग विभागात् तद्विधौ लोपो न विशेषणम् इति पारिशेष्यात् स्वरदीर्घयलोपेषु लोपाजादेशो नस्थानिवतिति विज्ञायते। तदुक्तं कैयटेन स्मृतिशास्त्रत्वाच्च अस्य एतावन्तो अर्थाः सन्निहिताः इत्येव अस्मात् प्रतीयते। ग्रहणवाक्यात् तु लक्ष्य संस्कारकं प्रक्रियावाक्यम् उपप्लवते इति सिद्धमिष्टम् इति तत्र उद्योते प्रदीपे उक्तमस्ति। एवञ्च अनेन व्याख्यानेन स्पष्टं यत् अननुकूल पदाव्यवधान रूप आसक्तेरभावेपि स्वरदीर्घयलोपेषु लोपाजादेशो नस्थानिवदिति बोधः स्वीकृतः। तेन ज्ञायते यत् केवलानां मंदबुद्धीनामेव आसक्तेः प्रयोजनं न तु व्युत्पन्नानामपि। अत्र पुनः प्रश्नः कश्चन मध्ये प्रकृतान्वय बोधाननुकूल पदाव्यवधानमासक्तिः इति लक्षणे पदाव्यवधानमिति उक्तमस्ति। तर्हि स्थाल्यामोदनं पचति इत्यत्र अधिकरण क्रियावाचक पदयोर्मध्ये ओदन पदेन व्यवधानमस्ति।
तर्हि उक्तलक्षणानुसारेण आसक्तेरभावात् कथं नात्र शाब्दबोधस्य बाधः इति चेत् सत्यं भवदुक्तरीत्या अत्र अधिकरणक्रियावाचकपदयोर्मध्ये ओदनपदेन व्यवधानमस्ति, तथापि तच्च पदं प्रकृतान्वयबोधस्य अनुकूलमेव न तु प्रकृतान्वयबोधस्य अननुकूलम् इति हेतोः नात्र उक्तलक्षणोक्तरीत्या आसक्तेर्हानिः, येन बोधः न स्यात्। अतः प्रकृते संबद्धवाक्ये अन्वेतुं योग्यस्यैव पदस्य मध्ये व्यवधानात् न तेन शाब्दबोधे किमपि प्रतिबन्धकम्। इत्येतावता आसक्तेर्विषयोऽपि समाप्तः। इतः परमवशिष्टं तात्पर्याख्यं सहकारिकारणं। तद्विषये निरूपयामि। तात्पर्यं हि शाब्दबोधजनने चतुर्थं सहकारिकारणं भवति। तत्र किं नाम तात्पर्यम् इति चेत् तल्लक्षणं तत्र ग्रन्थे एवम् उक्तमस्ति, एतद्वाक्यं पदं वा एतदर्थ बोधाय उच्चारणीयम् इति ईश्वर इच्छा। किं नाम तात्पर्यम्? एतद्वाक्यं पदं वा एतदर्थ बोधाय उच्चारणीयम् इति ईश्वर इच्छा तात्पर्यम् इति। लक्षणस्य अर्थस्तु स्पष्ट एव, यत् प्रकृतं वाक्यं पदं वा प्रयुज्यमानम् एतादृशस्य अर्थस्य बोधनाय उच्चारणीयम् इति ईश्वर इच्छा तात्पर्यम्। तेन वक्त्रा एतत् पदं श्रोतुः एतादृश अर्थबोधाय उच्चारणीयम् इति फलितम्। अत्र कश्चन प्रश्नः, यदि लक्षणोक्तरीत्या ईश्वर इच्छा स्थलमेव ग्राह्यं चेत् टी घु भादि पारिभाषिक पदेषु ईश्वर इच्छायाः अभावात् कथं बोधः भवति? यतो हि पाणिनिना टी संज्ञा घु संज्ञा भ संज्ञा कृता। तर्हि टीगु भादि पारिभाषिक पदेषु ईश्वर इच्छा नास्ति खलु। तर्हि तत्र ईश्वर इच्छायाः अभावात् कथं बोधः भवति इत्युक्ते अत्र अस्माकम् उत्तरं भवतां कृते, लक्षणे ईश्वरपदं शिष्टप्रयुक्तमात्रस्य उपलक्षणमिति बोध्यम्। अन्यथा टी घुभादि पारिभाषिक पदेषु ईश्वर इच्छायाः अभावात् शाब्दबोधो न स्यात्। तत्र तत्तदर्थ बोधेच्छया एव शास्त्रकार मात्र इच्छया तेषाम् उच्चारणात्। तथा च ईश्वर पदस्य शिष्टप्रयुक्तमात्रोपलक्षणत्वं न स्वीक्रियते चेत् तत्र शास्त्रकारोच्चारित पदेभ्यः बोध अनापत्तिः इष्यते च तत्रापि बोधः। अतएव तार्किक नव्यैः ईश्वर इच्छा शक्तिरित्यपेक्षया इच्छामात्रं शक्तिरिति स्वीकृतं। प्रपञ्चिनं च अस्माभिः शक्ति प्रकरणे तन्मद निरूपणावसरे तत्सर्वं भवद्भिः पुनः ततः स्मरणीयम्। इत्थं शाब्दबोधं प्रति वक्तृतात्पर्य निश्चयस्य हेतुत्वादेव सर्वे सर्वार्थवाचका इति शाब्दिकैः यदुच्यते तत्पक्षे घटपदात् पटस्य बोधो न भवति, यतः तत्र घटशब्दः कम्बुग्रीवादिमत्पदार्थस्य एव बोधाय उच्चार्यते इति भावः। नानार्थपदस्थले तु प्रयोक्तुः यदर्थविषयिणी इच्छा भवति सैव तात्पर्यम् इति तदुक्तं मूले नाम परमलघुमञ्जुषा ग्रन्थे अस्माकं नानार्थस्थले लोके तु एतत् पदं वाक्यं वा एतदर्थ प्रत्ययाय मया उच्चार्यते इति प्रयोक्तुरिच्छारूपम्। तेन एकमर्थं निश्चित्य प्रयोक्त्रा तत्पदस्य उच्चारितत्वात् नानेकार्थबोधप्रसङ्गः नानार्थस्थले। तात्पर्यनियामकञ्च लोके प्रकरणादिकमेव। प्रकरणादिना भर्तृयुक्ताः संयोगो विप्रयोगादयः एते ग्राह्याः। तेषां विषये शक्तिनियामक वर्णन प्रसंगे विस्तरेण चर्चा कृता आसीत्। तत्सर्वं भवन्तः ततः पुनः जानन्तु। इत्थं प्रकरणादि ज्ञानादेव सैन्धवमानय इत्यादौ भोजन प्रकरणे लवण प्रत्ययः युद्धावसरे च अश्वप्रत्ययः भवति लोके। वेदे तु सर्वत्र वेदवाक्ये ऐश्वर तात्पर्यात् अर्थबोधः इति। अत्र पूर्वपक्षी एवं कथयति, यदा प्रकरणादिभिः शक्तिः नियम्यते अस्य पदस्य अस्मिन् अर्थे शक्तिरिति तदा शक्त्यैव सर्वत्र निर्वाह संभवे
किमर्थं तात्पर्यस्य शाब्दबोधे कारणत्वम् अंगीकार्यम्। प्रश्नकर्तुः अयमाशयः यत् शक्ति प्रकरणे संयोगादीनां शक्ति नियामकत्वम् उक्तम्। अस्तु, तत्र तेषां प्रकरण नियामकत्वमपि, नाम तत्र तु शक्ति नियामकत्वम्, अत्र प्रकरण नियामकत्वमपि उक्तं। तथा च सर्वत्रापि शक्त्यैव निर्वाहः संभवति, शक्त्यैव निर्वाहः भवतु, तात्पर्यस्य न क्वापि आवश्यकता। इत्युक्ते सिद्धान्तिनः अयं पक्षः अत्र भवदुक्तरीत्या, नाम पूर्वपक्षयुक्तरीत्या शक्त्या सर्वत्रापि निर्वाहः न संभवति। यतः यदा एकस्य शब्दस्य अर्थद्वये शक्तिः तदा अस्मात् शब्दाद् अर्थद्वय विशेष्यकः बोधः जायते, अर्थद्वयेपि तस्य शब्दस्य शक्तिसत्वात्। तथापि तात्पर्यं तु क्व इति न जानीमः इति अनुभव विरोधोऽपि भवति। यतः वक्त्रा अर्थद्वये शक्तिमत् शब्दः उच्चारितः, तत्र अर्थद्वयस्यापि बोधो भवति, परन्तु तस्य तात्पर्यं कस्मिन् अर्थे इति संशयस्तु उत्पद्यते एव। तेन अत्र शक्त्या निर्वाहः न संभवति। अतएव पयानय इति वाक्ये प्रयुक्ते अप्रकरणज्ञस्य दुग्धं जलं वा आनेयम् इति प्रश्नः संगच्छते। पयः आनय इति उक्ते सति यः प्रयोज्यः भवति सः किम् आनेयं, दुग्धं वा जलं वा इति तस्य प्रश्नः भवति खलु, संशयः तत्संगच्छते। यदि अत्रापि शक्त्या एव निर्वाहः संभवश्चेत् पयः इत्यस्य दुग्धे जले च अर्थद्वये शक्तिसत्वात् संशय एव न स्यात् तस्य, यद् वक्त्रा कस्मिन् अर्थे अयं शब्दः प्रयुक्तः। एवञ्च तात्पर्यस्यापि अस्माभिः शाब्दबोधजनने हेतुत्वम् अंगीकरणीयमेव। इत्येतावता तात्पर्यनिरूपणमपि समाप्तम्। अधुना पूर्वस्मिन् पाठे तु आकांक्षा विषये उक्तम्, अत्र योग्यता आसक्तिः तात्पर्यमिति शाब्दबोध सहकारी कारणत्रयं सप्रपञ्चं निरूपितं। तस्य सर्वस्यापि अधुना संग्रहः उच्यते। नाम एतावता यत् पठितं भवद्भिः तत् एकवारं स्मार्यते संग्रहेण। पूर्वपाठे प्रतिपादितस्य आकांक्षाख्य शाब्दबोध सहकारी कारणस्य संक्षेपेण उपस्थापनम् अस्माभिः अस्मिन् पाठे अपि कृतमासीत्। ततः द्वितीयं सहकारी कारणं भवति शाब्दबोधस्य योग्यता इति। तद्धि परस्पर अन्वय प्रयोजक धर्मवत्वम् इति। योग्यतायाः स्वीकारादेव वह्निना सिञ्चति इति वाक्यं न युक्तं, तेन तत्र बोधोऽपि न भवति वह्नेः द्रवद्रव्यत्वाभावात्। जलस्य हि सेकक्रियायां करणत्वं संभवति, अस्ति च तस्मिन् द्रवद्रव्यत्वरूपा योग्यता। तत्र नैयायिकाः एतादृशस्थलेषु बाधज्ञानेन, नाम बाधसत्त्वे शाब्दबोधो न भवति, केवलं प्रत्येकं पदस्य बोधः इति वदन्ति। तद्ग्रन्थकारेण निराकृतं। यतः अस्मन्मते बोध एव शक्यः सर्वत्र वर्तते, तेन शशशृङ्गादीनां प्रातिपदिकत्वं च सिद्ध्यति इत्यपि विस्तरेण अस्माभिः प्रतिपादितं। ततः तृतीयं सहकारी कारणं भवति आसक्तिरिति। आसक्तिश्च प्रकृतान्वय बोध अननुकूल पदाव्यवधानम् इति। तेन गिरिर्भुक्तमग्निमान् देवदत्तेन इत्यत्र अनासन्ने बोधः नैव जायते, गिरिरग्निमान् इत्याद्यासन्ने एव बोधः भवति। इयं हि मंदबुद्धेरेव अविलंबेन शाब्दबोधे कारणं, व्युत्पन्नस्य तु आकांक्षादिवशात् बोधो जायते एव इत्यत्र न पदान्त सूत्रभाष्यं प्रमाणत्वेन उपन्यस्तं। तदुत्तरं तात्पर्याख्यस्य सहकारी कारणस्य प्रस्तावः कृतः। तद्धि एतद्वाक्यं पदं वा एतदर्थबोधाय उच्चारणीयम् इति ईश्वर इच्छारूपम्। अतएव सर्वे सर्वार्थवाचका इत्युक्तेपि न घटशब्दात् पटप्रत्ययः। नानार्थस्थले लोके तु तत्प्रयोक्तुरिच्छारूपं, तात्पर्य नियामकञ्च लोके प्रकरणादिकमेव। अतएव भोजन प्रकरणे सैन्धवमानय इत्युक्ते सैन्धवपदेन लवणस्य बोधः, युद्ध प्रकरणे तु अश्वस्य। एवं तर्हि प्रकरणादीनां शक्ति नियामकत्वे सर्वत्र शक्त्यैव निर्वाह संभवे, तात्पर्यस्य का वा आवश्यकता इति पूर्वपक्षिणा पृष्टे
अस्मात् शब्दात् अर्थद्वय विशेषको बोधो भवति अर्थद्वये शक्तिसत्त्वात् तात्पर्यं तु क्व इति न जानीमः इति अनुभव विरोधो भवति इति समाहितं तेन तात्पर्यम् अपेक्षितमेव अत एव पय आनय इत्युक्ते अप्रकरणज्ञस्य दुग्धं जलं वा आनेयम् इति प्रश्नः संगच्छते अनया रीत्या समाप्तोऽयं पाठः शुभं भूयात्।